ராம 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 ராம். ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 39th Sargam. Here, after the so many discussions with Hanuman, the Sita Devi get compromised, and here in this Sargam, this is the 39th Sargam, totally 54 slokams are here. All are requested to pray for yourself, universe, and the better health and wealth. एकोनसद्वारिंशः सर्गः सीता समाश्वासनम् मणिं तत्त्वा तदः सीता हनुमन्तमदा ब्रवीत् अविज्ञानमग्निञ्जातहद्दमेत्रामश्यतन्वदः मणिं तु दृष्ट्वा रामो वैत्रयाणां संस्कमर्ष्यति श्रीलीरोझनन्या मम च राज्ञो दशरथस्य च स भूयस्त्वं समुत्साह शोधितो हरिसद्दमः अस्मिन् कार्यसमारम्भे प्रचिन्त्य यदुद्धरं त्वमस्मिन् कार्यनिद्योगे प्रमाणं हरिसद्दमः हनुमन्यग्दमास्ताय दुःखक्षयो घरबलः हनुमन्यत्नमास्ताय दुःखक्षयकरो भवः हनुमन्यत्समास्ताय दुःखक्षयकरो भवः दशसिन्ध्यो यत्नो दुःखक्षयो करो भवेत् सदेवेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा आवन्द्यः वैदेही कमनायोभचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुदात्मजं बाष्पकत्कदया वाचा मैथिलीवाक्यमप्रमित् कुशलं हनुमन् प्रूया सहितौ रामलक्ष्मणौ सुग्रीवं च महामाध्यं वृत्तान् सर्वां च वानरान् प्रूयास्त्वं वानरे श्रेष्ठ कुशलं धर्मसंहितं यदा स महाबाहुर्मां धारयति राघवः अस्माद् दुःखाम्बुषं रोध्वं क्षमादुदातुमर्हसि जीवन्ति मां यथा रामः शाम्भवयदि कीर्तिमान् तत्तदा हनुमन्वाश्यं वाशाधर्मभवाप्नुहि नित्यमुत्साहयुक्ता च वाच श्रुत्वा द्वयेरिताः वर्धिष्यते दाशरथे पौरुषं मदवादये मत्सन्देशयुता वासस्वन्दश्रुत्वैव राघवः पराक्रमविधिं वीरो विधिवद् संवितास्यति सीताया वसनं श्रुत्वा हनुमान् मारुदात्मजः चिरञ्जयविमिताय वाक्यमुद्धरमब्रवीत् क्षिप्रमेष्यधिकागुस्तो हर्यश्वप्रुवैर्वृतः यस्ते यदि विजद्यारिशोकं व्यपनयिष्मति न हि पश्यामि मर्देषु नामरेश्वरेषु वा यस्तस्य शिबितो बाणान् स्थाणुमुत्सहते क्रदः अभ्यर्कमपि पर्जन्यपि वैवस्वतं यमं स हि सोढुं रणे सक्तस्तवा हेतुर्विशेषदः स हि सागरपर्यन्तां महिंसा विदुमर्हति त्वन्निमित्तो हि रामस्य जयोः कनकनन्दिनिः दश्यतद्वशनं श्रुत्वा सम्भक् सत्यं सुभाषितं जानकी बहुमनेन वसनं सेदमब्रवीत् तदस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः
भर्तृस्नेहान्वितं वाग्यं सौहार्दादनुमयेत् यदि वा मन्यसे वीर वसैकः मन्त्रिमः कस्मिन्नोतो संवृते देशे विश्रान्त शोकमिष्यसि मम शैवाल्वभाग्याय सान्निध्याद्धववानरः अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत् गदेहि करसादूल पुनरागमानायतो प्राणनाम हि सन्देहो मम स्यान्नात्र संशयः दवा दर्शनजसको भूयो मां परिदापयेत् दुःखातु कवरामृष्टा दीपन्निलवानरः अयं च वीरः सन्देहस्तष्टदीव ममाग्रदः सुमहां सुष्टुः येषु हर्युदोः हरीश्वरः गतं नु गलु दुष्पारं दरिष्यन्ति महोदधिं दानि हर्युषिकसैन्यानि दौवा दशरथात्मजौ त्रयाणमेव भूतानां सागरस्याश्यलङ्कने शक्तिस्याद्वैनदेयस्य दव वा मारुदस्य वा एतस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं वच्यसि समाधानं द्वं हि कार्यविताम्बरः काममश्यध्वमेवैक कार्यश्वपरिसाधने प्रियाद्धा वीररग्न परवीरग्न यशस्यस्ते भवोदये बलैः समस्यन्ति मां रावणं जित्य संयुगे विजयी स्वपरीं यया दत्तु मे श्याम यशस्करं सरेन्दुस्सङ्गुस्त्वां कृत्वा लङ्कां परवार्दनः मां नरेद्याजिगगुस्तव तद्दश्य शत्रुसम्भवेत् तत्यदादश्य विक्रान्तमनुरूपं महात्मनः भवेदाहवशूरस्य ददातुमुपादयः ददर्होपहितं वाग्यं सहितं हेतुसंहितं निशस्य हनुमाद्येशं वाग्यमुद्रमब्रवीत् देविहर्यस्य हन्याणामीश्वरप्लवतं वरः शुक्रीवसन्द्वा सम्पन्न सदा वर्धे कृतनिश्चयः शवानरसहस्राणां कोडीभिरपिशंवृतः क्षिप्रमेयदी वैदेही राक्षसानां निबर्भकः दश्य विक्रमसम्पन्ना सन्दनन्तो महाबलः मनःसङ्कल्पा सम्पादनिदेशा हरये स्थिता येषां नो वरिनादस्तन्न निर्यग्झन्ते गति न स कर्मसु सीदन्ति महत्स्वमिततेजस अशगृद्धैर्महात्शोकः ससागरयदे गदाधरः प्रदक्षिणैकृताः भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाः तुल्याञ्च सन्धिहत्रवणोगसः मत्तप्रत्यकरगच्छिन्न नास्ति सुग्रीवावसन्धितो अहं दावदिह प्राप्त किं पुनस्ते महाबलः न हि प्रभृष्टा पश्यन्ते प्रेष्यन्ते हीदरे जना न तवम्बरिदाबेन देयी शोको व्यनतुबे ये गोद्भातेन दे लङ्कामेष्यन्ति हर्यूतबाः मम पृष्ठगतौ तौ च चन्द्रसूर्यवियोगितौ द्वत्सगासमहासन्निधौ नृसिंहालाकमिष्यत दौ हि वीर्येण नरौ सहितौ रामलक्ष्मणौ आकम्य नगरीं लङ्कां हायगैर्विदमिष्यत सगनं रावणं हत्वा राघवो रघुनन्दनः द्वामाताय वरारोहे स्वरं प्रतियास्यति तदा सुजिते पत्रं ते भवद्वं कालकाङ्क्षिणे न शिरादृश्यसे रामं प्रजन्दकौमिनाः निहते राक्षसेन्द्रियस्मिन् सपुत्रा मे बान्धवे द्वं समेष्यासि रामेण ससाङ्गेन वरोहिणी क्षिप्रं त्वं देवी शोकस्य वारं यास्यस्विनी मैथिली रावणं शैलरामेण निहतं दृश्यसे शिरात् एवमाश्वस्य वैदेहीं हनुमान् मारुदात्मजः कमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिग्नं त्रिदद्दान्तं क्षिप्रं द्रश्यति राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारम् उपस्थितं नगद्धं श्रायुधश्वीरान् सिंहच्छार्दूलविक्रमान् वानरान् वारणेन्द्रावान् क्षिप्रं द्रश्यसि रङ्गदान् शैलाम्बुधनिगाशानं लङ्कामलयसानुषु नर्ददां कविमुग्ध्यानमार्ये यूतान्यने च शतुमर्मणि कोरेण ताडिदो मन्मदेशन न शर्म सपदे रामः सिंहार्जिते इव द्विविह मारुतो देवि शोकेन मा भूते मनसो प्रियं शशिवबध्या चक्रेण
भर्द्रानादवदिह्यसि रामाद्विशिष्टगो अस्य सन्धिरे कश्चित् सौमिध्रिणा समः अग्निमारुतमल्पौदौ प्रादरौ दवर्षब्जिजो नास्मिच्छिद्रं वद्येहि देवि देशे रोणैघतैत्रुवे न देशीरोरघमणं प्रियस्य क्षमस्वमत्सङ्गमकालमद्रम् इति श्रीमद्रामायणे सुन्दरकाण्डे एकोनषद्वारिंशः सर्गः. Thus Srimad Valmiki Ramayana, the sage Valmiki in this Sundarakanda Parayanam says in this 39th Sargam, Sita is now compromising that the Hanuman is saying all the fantastically saying about Sri Ramachandra Murti. Thus today this Sundarakanda Parayanam completed. Next continues very soon. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. Jai Bol Anjaneya Swami ki Jai.